इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। विदेशमन्त्रिणा डॉ एस जयशंकरेण अद्य नवदिल्ल्यां भारत-पाकिस्तानयोः मध्ये संवादाय कस्यापि तृतीयपक्षस्य मध्यस्थता निराकृता। रक्षामन्त्रिणा राजनाथसिंहेन सिन्दूराभियानस्य सफलतायां सशस्त्रसैन्यबलानि वर्धापितानि। तेनोक्तं यत् पाकिस्तानस्य हस्तयोः परमाणु अस्त्रं सुरक्षितं नास्ति। IAEA इति अन्ताराष्ट्रिय परमाणु ऊर्जाभिकरणेन एतत् स्वस्य निरीक्षणे स्वीकर्तव्यम्। जम्मूकश्मीरस्य पुलवामा जनपदस्य नादरगांव इत्यत्र सुरक्षाबलैः सह संघर्षे 3 आतङ्कवादिनो व्यापादिताः। राष्ट्रपतिः द्रौपदी मुर्मुः तमिलनाडु विधेयक प्रकरणे सर्वोच्चन्यायालयस्य निर्णयान्तर्गतं न्यायालयात् प्रश्नान् अपृच्छत्। अपि च खेलो इंडिया यूथ गेम्स इति युवक्रीडा महोत्सवस्य समापन समारोहः अद्य पटनानगरे आयोजयिष्यते। अथ वार्ताः विस्तरेण। विदेशमन्त्रिणा डॉ एस जयशंकरेण अद्य नवदिल्ल्यां भारत-पाकिस्तानयोः मध्ये संवादाय कस्यापि तृतीयपक्षस्य मध्यस्थता निराकृता। उक्तं च यत् पाकिस्तानेन सह कस्मिन् अपि विषये संवादः केवलं द्विपक्षीयाधारेण एव भविष्यति। राजधान्यां नवदिल्ल्याम् एकस्मिन् वार्ताहरसम्मेलने विदेशमन्त्री अवोचत् यत् पाकिस्तानेन सह अवशिष्टविषयेषु केवलं तेनाधिकृत भारतीय कश्मीरक्षेत्रस्य विमोचनम् एव वर्तते। विदेशमन्त्री सबलम् अवोचत् यत् वर्षेभ्यः अयं राष्ट्रियसहमतेः विषयः वर्तते। भारतस्य दृष्टिकोणे किमपि परिवर्तनं नैव आगतम्। तेन उक्तं यत् पाकिस्तानेन सह संवादः केवलम् आतङ्कवादविषये एव भविष्यति। मन्त्रिणा उक्तं यत् पाकिस्तानाय तेषाम् आतङ्किनां सूचिः प्रदत्ता ये तेन भारताय समर्पणीयाः सन्ति। विदेशमन्त्री अवोचत् यत् सिन्धुजलसन्धिः तावत् स्थगिता भविष्यति यावत् पाकिस्तानेन पारसीम्नः आतङ्कवादे विश्वसनीयम् अवरोधं नैव स्थापयिष्यते। अमेरिकया सह व्यापारविषये तेनोक्तं यत् संवादो विधीयते। कापि व्यापारसन्धिः देशद्वयाय लाभदायिका स्यात्। भारतस्य इयमेव अपेक्षा वर्तते। रक्षामन्त्री राजनाथसिंहः अवोचत् यत् सिन्दूराभियानं विगतेभ्यः दशकेभ्यः पाकिस्तानात् अथ पाकिस्तानाधिकृतकश्मीरात् प्रसृतातङ्कवादं विरुध्य भारतस्य कठोरकार्याचरणं वर्तते। रक्षामन्त्री अद्य श्रीनगरे सैनिकान् सम्बोधयन् सिन्दूराभियानस्य सफलतायै भारतीयसेनायाः शौर्यं कुशलतापूर्वकं विहितं कार्याचरणं च श्लाघितवान्। अमुना उक्तं यत् राष्ट्रं तेषां शौर्ये समर्पणे संकल्पे च गौरवम् अनुभवति। हमारे प्रधानमंत्री माननीय नरेंद्र मोदी जी के कुशल नेतृत्व और मार्गदर्शन में ऑपरेशन सिंदूर के दौरान आपने जो कुछ भी किया है उस पर पूरे देश को गर्व की अनुभूति हो रही है। मैं अभी भले ही आपका रक्षा मंत्री हूं, लेकिन उससे पहले तो मैं भारत का एक नागरिक हूं। रक्षा मंत्री के साथ साथ मैं आज भारत के नागरिक के रूप में भी आप सबके प्रति आभार व्यक्त करने के लिए यहाँ मौजूद हूँ। रक्षामन्त्रिणा उक्तं यत् विश्वेन दृष्टं यत् कथं पाकिस्तानेन भारतं विरुध्य दायित्वरहितम् आचरणं विहितम्। तेनोक्तं यत् पाकिस्तानस्य हस्तयोः परमाणु अस्त्रं सुरक्षितं नास्ति, अथ च पाकिस्तानस्य परमाणु अस्त्रम् अन्ताराष्ट्रिय परमाणु ऊर्जाभिकरणेन स्वस्य निरीक्षणे स्वीकर्तव्यम्। पूरी दुनिया ने देखा है कि कैसे गैर जिम्मेदाराना तरीके से पाकिस्तान द्वारा भारत को अनेक बार एटमी धमकियां दी गई हैं। श्रीनगर की धरती से मैं पूरी दुनिया के सामने यह सवाल उठाना चाहता हूं कि क्या ऐसे गैर जिम्मेदार और रोग नेशन के हाथों में परमाणु हथियार सुरक्षित हैं? मैं मानता हूं कि पाकिस्तान के एटमी हथियारों को इंटरनेशनल एटॉमिक एनर्जी एजेंसी की निगरानी में लिया जाना चाहिए। अवधेयमस्ति यत् सिन्दूराभियानस्य आरम्भानन्तरं रक्षामन्त्रिणः राजनाथस्य सिंहस्य प्रथमेयं जम्मूकश्मीरयात्रा वर्तते। पहलगामस्थाने अप्रैल मासस्य 22 दिनाङ्के दुरापन्नस्य
आतङ्क्याक्रमणस्य प्रत्युत्तरे सिन्दूराभियानस्य अन्तर्गतं भारतेन पाकिस्ताने अथ पाकिस्तानाधिकृतकश्मीरे आतङ्कशिबिराणि लक्ष्यीकृतानि। अत्र अवसरे राज्यपालः मनोज सिन्हा, मुख्यमन्त्री अमर अब्दुल्ला, सैन्यप्रमुखः जनरल बिपिन द्विवेदी, अन्ये च वरिष्ठाः सैन्याधिकारिणाः उपस्थिताः अवर्तन्त। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। तमिलनाडु विधेयक प्रकरणे सर्वोच्च न्यायालयस्य निर्णयानन्तरं राष्ट्रपतिः द्रौपदी मुर्मुः न्यायालयात् प्रश्नान् अपृच्छत्। तयोक्तं यत् संविधाने निर्धारितसमयसीमायाः व्यवस्था न विद्यते सत्यपि विधेयकानां स्वीकृतये राज्यपालेभ्यः समयसीमा निर्धारिता भवितुं शक्यते न वा। संविधानस्य 43-उत्तरैकशततमस्य अनुच्छेदस्य प्रथमभागस्य अन्तर्गतं राष्ट्रपतिं प्रति विधिलोकमहत्वस्य विषयेषु सर्वोच्चन्यायालयस्य परामर्शाधिकारो वर्तते। राष्ट्रपतिना मुर्मुवर्यया 14 प्रश्नेषु न्यायालयस्य अभिमतं पृष्टम्। अस्मिन् उक्तं यत् संविधानस्य 201 अनुच्छेदयोः राज्यपालैः राष्ट्रपतिना च विधेयकानां स्वीकृतेः प्रक्रिया निर्धारिता विद्यते। तस्याः अन्तर्गतं कस्याः अपि समयसीमायाः विशेषप्रक्रियायाः सम्बद्धावश्यकतानाम् उल्लेखो न वर्तते। राष्ट्रपतिना शीर्षन्यायालयः प्रोक्तं यत् संविधानस्य 200 अन्तर्गतं यदा राज्यपालं प्रति विधेयकानुमोदनाय प्रेष्यते तदा तस्य पार्श्वे कः संवैधानिकः विकल्पो भवति। एतदतिरिच्य इदमपि पृष्टं यत् यदि विधेयकेषु राज्यपालैः संविधानस्य अनुसारं स्वीकृतः निर्णयः न्यायसङ्गतः भवेत् तदा संविधानस्य 61 अनुच्छेदस्य अन्तर्गतं तेषां निर्णयेषु कदा न्यायिकसमीक्षा पूर्णता अवरोद्धुं शक्यते। राष्ट्रपतिना मुर्मु इत्यनया सर्वोच्चन्यायालयस्य तस्मिन् निर्देशे प्रश्नोत्थापितः यस्मिन् उक्तमस्ति यत् विधेयकेषु निर्धारितावधौ स्वीकृतिः न प्रदानस्य स्थितौ तत् विधेयकं स्वतः स्वीकृतम् इति मन्यते। जम्मूकश्मीरस्य पुलवामा जनपदस्य नादरगांव इत्यत्र सुरक्षाबलैः सह संघर्षे 3 आतङ्कवादिनो व्यापादिताः। अयं संघर्षः प्रातः एव आरब्धः। कश्मीरस्य आरक्षिमहानिदेशकः BK विरदी इत्येषः आकाशवाण्या सह संवादे अवोचत् यत् अभियानावधौ 3 आततायिनः व्यापादिताः। घटनास्थलात् तेषां शरीराणि निगृहीतानि। भारतस्य सैन्यबलेन मणिपुरस्य चन्देल जनपदे सन्दिग्धोग्रवादसमूहस्य 10 सदस्याः व्यापादिताः। पूर्वभागस्थेन सैन्यबलेन एकस्मिन् सामाजिकसञ्चारपटले प्रोक्तं यत् विशेषगोपनीयप्रतिवेदनाधारेण सैन्यदलेन क्षेत्रे एकम् अभियानम् आरब्धम्। अभियानावधौ उग्रवादिभिः सैन्यबले प्रहारो विहितः। प्रत्युत्तरिते गोलिकाप्रहारे 10 उग्रवादिनः व्यापादिताः। ततः सेनया बृहन्मात्रायाम् अस्त्राणि विस्फोटकानि च प्राप्तानि। इम्फाल् नगरात् अस्माकं वार्ताहरेण सूचितं यत् कार्याचरणम् इदानीम् अपि प्रवर्तते। संस्कृति पर्यटनमन्त्री गजेन्द्रसिंह शेखावतः अद्य उक्तवान् यत् वैशाख बुद्धपूर्णिमा सभ्यागतोत्सवस्य अस्ति, न तु केवलं धार्मिकोत्सवः। नवदिल्ल्याम् उत्सवे प्रवदन् सः प्रतिपादितवान् यत् बौद्धाः आदर्शाः सार्वत्रिकसत्याः च सन्ति। इमे विश्वे कोटिशः जनानां मध्ये प्रतिध्वनिताः सन्ति। मन्त्रिणा उक्तं यत् भगवतः बुद्धस्य रिक्थेषु पवित्रस्थलानि शिक्षायाः वैश्विकप्रसारः च अन्तर्भवति। खेलो इंडिया यूथ गेम्स इति युवक्रीडा महोत्सवः अद्य सम्पन्नतां याति। समापनसमारोहः बिहारस्य पटनानगरे कंकड़बागा स्थिते पाटलिपुत्र क्रीडा परिसरे अद्य सायम् आयोजयिष्यते। पदकतालिकायां 49 पदकैः सह महाराष्ट्रं शीर्षस्थं वर्तते। 7 पदैः सह हरियाणा द्वितीये स्थाने वर्तते इति वार्ताः।